सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। टाटा टेक्सटैल संघस्य सूडियो नाम प्रशस्त वस्त्रनिर्माण शृङ्खलां विरुद्ध्य रिलयन्स् संघः चैना राष्ट्रस्य शीन् इति वस्त्रनिर्माणसंघेन साकं भारतराष्ट्रे परस्परसहकरणार्थं प्रवर्तितुं हस्ताक्षरं कृतवान्। अधुना शीन् चीना वस्त्रनिर्माण संघस्य 50+ राष्ट्रेषु सान्निध्यमस्ति। एकवर्षात् पूर्वं द्वावपि संघौ भारतराष्ट्रे वस्त्रनिर्माणार्थं प्रवर्तितुं हस्ताक्षरं कृतवन्तौ आस्ताम्। भारतराष्ट्रे वस्त्राणि निर्माय अन्ताराष्ट्रेषु विपणनं कर्तुमेव आशयः। आगामिनि राष्ट्रे भारतराष्ट्रस्य सहस्राधिकवस्त्रनिर्माणशालायां शीन् ब्राण्ड् नाम्ना सर्वेषां कृते वस्त्राणि बहिरागच्छन्ति इति रिलयन्स् संघः न्यवेदयत्। अस्मिन् वर्षे भारतराष्ट्रस्य जनसंख्या 40+ कोटि संख्यायाः उपरि अतिक्रामति इति ऐक्यराष्ट्र संघटनायाः आवेदनं। 25-2000 जनसंख्या आवेदनद्वारा बृहत्तमजनसंख्या राष्ट्रेषु प्रथमस्थाने एव भारतस्य स्थानं। द्वितीयस्थाने चैना राष्ट्रं 40 कोटि संख्यायामेव वर्तते। आगामिनि 40 वर्षे जनसंख्या 80 कोटि संख्यां यावत् वर्धयित्वा पुनः ऊनत्वं गमिष्यतीति UNFPA आवेदयति। धन्यवादः।